यदि पश्यामि तं विष्णो मधुना स्तम्भमध्यगम् तर्हि त्वां न वदिष्यामि भविष्यति द्विधान्यथा। प्रह्लादोऽपि तथा दृष्ट्वा दध्यो तं परमेश्वरम् पुरोक्तं तद्वच स्मृत्वा प्रणनामं कृताञ्जलिः। तावत् प्रस्फुटितस्तम्भो वीक्षितो दैत्यसूनुना आदर्शरूपो दैत्यस्य खड्गतो य प्रतिष्ठितः। तन्मध्ये दृश्यते रूपं बहुयोजनमायतम् अतिरौद्रं महाकायं दानवानां भयङ्करं महानेत्रं महावक्त्रं महादष्ट्रं महाभुजं महानखं महापादं कालाग्निसदृशाननं कर्णान्तकृतविस्तार वदनं चातिभीषणम्। कृत्वे त्वं नारसिंहं तौ ययो विष्णुस्त्रिविक्रमः नरसिंहस्तम्भमध्यान् निर्गत्य प्रणनाद च निनादश्रवणादैत्य नरसिंहमवेष्टयन् तान् हत्वा सकलांस्तत्र स्वपौरुषपराक्रमात् बभञ्ज च सभां दिव्यां हिरण्यकशिपुर्नृप वारयामासुभ्येत्य नरसिंहं महाभटाः ते तु राजञ्छणादेव नरसिंहेन वै हताः। ततः शस्त्राणि वर्षन्ते नरसिंहे प्रतापिने स तु क्षणेन भगवान् हत्ता तद्बलमोजसा ननाद च महानादं दिशाशब्देन पूरयन् तान् मृतानपि विज्ञाय पुनरन्यान् महासुरः अष्टाशीतिसहस्राणि हेतिहस्तान् समादिशत् तेऽप्यागत्य च तं देवं रुरुधु सर्वतो दिशम् हत्वा तानखिलान् युद्धे युद्धमानो ननादसः पुनः सभां बभञ्जासो हिरण्यकशिपो शुभाम् तान् हतानपि विज्ञाय क्रोधसंरक्तलोचनः ततो हिरण्यकशिपो निश्चक्राम महाबलः उवाच च महीपाल दानवान् बलदर्पितान् हन्यतां हन्यतामेष गुह्यतां गुह्यतामयम् इत्येवं वदतस्तस्य प्रमुखे तु महासुरान् युध्यमानान् रणे हत्वा नरसिंहो ननाद च ततो ते द्रुद्रुबुद्धत्य हतशेषा दिशो दश तावद्धता युध्यमाना दैत्या कोटिसहस्रशः नरसिंहेन यावच्च नभो भागं गतो रविः शस्त्रार्षवर्षचतुरं हिरण्यकशिपुं जवात् प्रगृह्य तो बलाद्राजन् नरसिंहो महाबलः सन्ध्याकाले गृहद्वारे स्थित्वा रोस्थाप्य तं नृपं वज्रतुल्यमहोरस्कं हिरण्यकशिपुमरुषा नखैकिसलयमिव दारयत्याह सोऽसुरः यत्राखण्डलदन्ति दन्तमुसला न्याखण्डितान्याहवे धारा यत्र पिनाकपाणिपरशो राकुण्ठतामागमत् तन्मे तावदुरो नृसिंहकरजे व्याधिर्यते साम्प्रतं देवै दुर्जनतां गते तृणमपि प्रायोप्यवज्ञापये एवं वदति दैत्येन्द्रे ददार नरकेसरे हृदयं दैत्यराजस्य पद्मपत्रमिव द्विपः शकले द्वेतिरो भूते नखरन्ध्रे महात्मनः ततः क्व यातु दुष्टोऽसा वितदेवोऽति विस्मितः निरीक्ष्य सर्वतो राजन् वृथे तत्कर्म मे भवत् इति सञ्चित्य राजेन्द्र नरसिंहो महाबलः व्यधूनयत्करावच्चे ततस्ते शकले नृप नकरन्ध्रान्निपतिते भूमौ रेणुसमे हरे दृष्ट्वा व्यतेतसंरोषो जहास परमेश्वरः पुष्पवर्षं च वर्षन्तो नरसिंहस्य मूर्धने देवास ब्रह्मका सर्वे आगता प्रेतसंयुता आगत्य पूजयामासुर नरसिंहं परं प्रभुं ब्रह्मा च दैत्यराजानं प्रह्लादमभिषेचयत् धर्मे रते समस्तानां जनानामभवत्तदा इन्द्रोऽपि सर्वदेवस्तु हरिणं स्थापितो दिवे नरसिंहोऽपि भगवान् सर्वलोकहिताय वै
श्रीशैलशिखरं प्राप्य विश्रुतः सुरपूजितः स्थितो भक्तः हितार्थाय अभक्तानां क्षयाय च इत्येतन्नरसिंहस्य माहात्म्यं य पठेन्नरः शृणोति वा नृपश्रेष्ठ मुच्यते सर्वपातकैः नरो वा यदि वा नारे शृणोत्याख्यानमुत्तमं वैधव्या दुःखशोकाच्च दुष्टसङ्गात् प्रमुच्यते दुःशीलोऽपि दुराचारो दुष्प्रजो दोषकर्मकृत् अधर्मिष्टो न भोगे च शृण्वन् शुद्धो भवेन्नरः हरे सुरेशो नरलोकपूजितो हिताय लोकस्य चराचरस्य कृत्वा विरूपं च पुरात्ममायया हिरण्यकं दुःखकरं न कश्चिनत् इति श्रीनरसिंहपुराणे नरसिंहप्रादुर्भावे नाम 44तमोऽध्यायः। अथ 45तमोऽध्यायः। वामन अवतार की कथा। मार्कण्डेय उवाच शृणुराजन् समासेन वामनस्य पराक्रमं बलियागे हता येन पुरा दैत्यासहस्रशः विरोचनसुतः पूर्वं महाबलपराक्रमः त्रैलोक्यं बुभुजे जित्वा देवानिन्द्रपुरोगमान् ततः कृशतरा देवा बभूवुस्तेन खण्डिताः इन्द्रं कृशतरं दृष्ट्वा नष्टराज्यं नृपोत्तमा अदितिर्देवमाताया सा तप्यर्पत् परमं तपः तुष्टाववाग्भिरिष्टाभिः प्रणिपत्य जनार्दनं ततस्तुत्याभिसन्तुष्टो देवदेवो जनार्दनः स्थित्वा तत्पुरतो च मुवाच मधुसूदनः तव पुत्रो भविष्यामि सुभगे बलिबन्धनः इत्युक्त्वा तां गतो विष्णु स्वगृहं सा समाययौ ततः कालेन सा गर्भम् अवाप नृपकश्यपात् अजायत् स विश्वेशो भगवान् वामनाकृतिः तस्मिन् जाते समागत्य ब्रह्मा लोकपितामहः जातकर्मादिका सर्वा क्रियास्तत्र चकार वै कृतोपनयनो देव ब्रह्मचारे सनातनः अदितिं चाप्यनुज्ञाप्य यज्ञशालां बलिर्ययो गच्छता पादविक्षेपात् चचाल सकलामहि यज्ञभागान् न गृह्णन्ते दानवश्च बलिर्मखात् प्रशान्ताश्चाग्नयस्तत्र ऋत्विजो मन्त्रतश्च्युता विपरीतमिदं दृष्ट्वा शुक्रमाह महाबलः न गृह्णन्ते मुने कस्मात् द्रविर्भागं महासुरा कस्माच्च वह्नय शान्ता कस्माद्भुश्चलते द्विजः कस्माच्च मन्त्रतो भ्रष्टा ऋत्विजा सकला अमे इत्युक्तो बलिना शुक्रो दानवेन्द्रो वचो ब्रवीत् शुक्र उवाच हे बले शृणु मे वाक्यं त्वया देवान् निराकृताः तेषां राज्यप्रदानाय आदित्यामच्युतो परः देवदेवो जगद्योनि सञ्जातो वामनाकृतिः स त्वा गच्छति ते यज्ञं तत्पादन्यासकम्पिता चलते यं मही सर्वां तेनाद्यासुरभूपते तत्सन्निधानदसुरा न गृह्णन्ते हविर्मखे तवाग्नयोऽपि वैशान्ता वामनागमनाद्विभो ऋत्विजश्च न भासन्ते होममन्त्रो बलेऽधुना असुराणां श्रियो हन्ते सुराणां भूतिरुत्तमा इत्युक्तः स बलिप्राह शुक्रं नेते मताम्बरः शृणु ब्रह्मन् वचो मे त्वम् आगते वामने मखे यन्मया चाद्य कर्तव्यं वामनस्यास्य धीमतः तन्मे वद महाभाग त्वं हि न परमो गुरुः। मार्कण्डेय उवाच एते सञ्चोदित शुक्र स राजा बलिना नृप तमुवाच बलिं वाक्यं ममापि शृणु सम्प्रतं देवानामपकाराय भवतां संज्ञयाय च स नूनमायाति बले तव यज्ञेन संशयः आगते वामने देवे त्वया तस्य महात्मनः प्रतिज्ञानैव कर्तव्या ददामि तत्तवेति वै इति श्रुत्वा वचस्तस्य बलिर्बलवताम्बरः उवाच तां शुभां वाणीं
शुक्नुमात्मा पुरोहितम्। आगते वामने शुक्र यज्ञे मे मधुसूदने, न शक्यते प्रतिख्यातुं दानं प्रति मया गुरो, अन्येषामपि जन्तूनाम् इत्युक्तं ते मयाधुना। किं पुनर्वासुदेवस्य आगतस्य तु शङ्गिणः, त्वया विघ्नो न कर्तव्यो वामनेत्रागते द्विज। यद्यद्द्रवं प्रार्थयते तत्तद्द्रव्यं ददाम्यहम्, कृतार्थोऽहं मुनिश्रेष्ठ यद्यागच्छति वामनः। इत्येवं वदतस्तस्य यज्ञशालां स वामनः, आगत्य प्रविवेशाथ प्रशंस बलिर्मखम्। तं दृष्ट्वा सहसा राजन् राजा दैत्याधिपो बलिः, उपचारेण सम्पूज्य वाक्यमेतदुवाचः। यद्यत् प्रार्थयसे मां त्वं देवदेव धनादिकम्, तत्सर्वं तव दास्यामि मां याचस्वाद्य वामन। इत्युक्तो वामनस्तत्र नृपेन्द्रबलिना तदा, याचयामास देवेश भूमिर्देहि पदत्रयम्। ममाग्ने शरणार्थाय न मेऽर्थेऽस्ति प्रयोजनम्। इत्युक्तो वामनेनाथ बलिप्राह च वामनम्, पादत्रयेण चेत्तृप्ते मया दत्तं पदत्रयम्। एवमुक्ते तु बलिना वामनो बलिमब्रवीत्, दीयतां मे करेतोऽयं यदि दत्तं पदत्रयम्। इत्युक्तो देवदेवेन तदा तत्र स्वयं बलिः, सजलं हेमकलशं गृहीत्वोत्थाय भक्तितः, यावत् स वामनकरे तोयं दातुमुपस्थितः। तावत् शुक्रकलशगो जलधारं रुरोदः, ततश्च वामन क्रुद्ध पवित्राग्रेण सत्तम, उदके कलशद्वारे तच्छुक्राक्षिम् अवेधयत्। ततो व्यपगतः शुक्रो विद्धेकाक्षो नरोत्तम, तोयधारा निपतिता वामनस्य करे पुनः। करे निपतिते तोये वामनो बभ्रदक्षिणात्, पादेनैकेन विक्रान्ता तेनैव सकलामहि। अन्तरिक्षं द्वितीयेन द्योस्तृतीयेन सत्तम, अनेकान् दानवान् हत्वा त्रिभुवनं बले। पुरन्दराय त्रैलोक्यं दत्त्वा बलिमुवाचः, यस्मात् ते भक्तितो दत्तं तोयमद्य करे मम। तस्मात् ते साम्प्रतं दत्तं पातालतलमुत्तमम्, तत्र गत्वा महाभाग भुङ्क्षत्वं मत्प्रसादतः। वैवस्वतेऽन्तरे ते पुनरिन्द्रो भविष्यते। प्रणम्य च ततो गत्वा तलं भोगमवाप्तवान्, शुक्रोऽपि स्वर्गमारुह्य प्रासाद्वामनस्य वै। समागतस्त्रिभुवनं राजन् देवसमन्वितः, यस्मरेत् प्रातरुत्थाय वामनस्य कथामिमाम्। सर्वपापविनिर्मुक्तो विष्णुलोके महीयते, इत्थं पुरा वामनरूपमास्थितो हरिर्बले हृत्य जगत्त्रयं नृप। कृत्वा प्रसादं च दिवोकसम्पते, दत्त्वा त्रिलोकं स्वययो महोदधिम्। इति श्रीनृसिंहपुराणे वामनप्रादुर्भावे 45तमोऽध्यायः। अथ 46तमोऽध्यायः। परशुराम अवतार की कथा। मार्कण्डेय उवाच, अतः परं प्रवक्ष्यामि प्रादुर्भावं हरे शुभम्। जामदग्न्यं पुरा येन छत्रमुत्सादितं शृणु। पुरा देवगणैर्विष्णु स्तुतक्षीरोद्दधो नृप। ऋषिभिश्च महाभागे गजदमग्ने सुतोऽभवत्। परशुराम इति ख्याता सर्वलोकेषु सप्रभुः। दुष्टानां निग्रहं कर्तुम् अवतीर्णो महीतले। कृतवीर्यस्तुतः श्रीमान् कार्तवीर्यो भवत्पुरा। दत्तात्रेयं समाराध्य चक्रवर्तित्वमाप्तवान्। स कदाचिन् महाभागो जमदग्न्याश्रमं ययौ। जमदग्निस्तुतं दृष्ट्वा चतुरङ्गबलान्वितम् उवाच मधुरं वाक्यं कार्तवीर्यनृपोत्तमम्।
मुच्यतामत्र ते सेना अतिथिस्तं समागतः वन्यादिकं मया दत्तं भुक्त्वा गच्छ महामते प्रमुच्य सेनां मुनिवाक्यगौरवात् स्थितो नृपस्तत्र महानुभावः आमन्त्र राजन्नमलङ्घ्य कीर्ते मुने सधेनुं च दुदोह दुग्धिं हस्तस्वशाला विविधा नराणां गृह्णानि चित्राणि च तोरणानि तामन्तयोग्यानि शुभानि राजन् समिच्छतां यानि सुखान्यकानि गृहं वरिष्ठं बहुभौमिकं पुनः समन्वितं साधुगुणैरुपस्करे दुग्ध्वा प्रकल्पं मुनिराह पार्थिवं गृहं कृतं ते प्रविशेह राजन् इमे च मन्त्रे प्रवराजनास्ते गृहेषु दिव्येषु विशन्तु शीघ्रम् हस्तस्वजात्यश्च विशन्तु शालां भृत्याश्च नीचेषु गृहेषु सन्तु इत्युक्तमात्रे मुनिना नृपोऽसो गृहं वरिष्ठं प्रविवेश राजा अन्येषु चान्येषु गृहेषु सत्सु मुनि पुनः पार्थिवमाबभाषे स्नानप्रदानार्थमिदं मया ते प्रकल्पितं स्त्रीशतमुत्तमं नृप स्नाहामि त्वमद्य यथा प्रकामं यथा सुरेन्द्रो दिवि नृत्यगीते स स्नातवांस्तत्र सुरेन्द्रवृष्णो गीतादिशब्दैर्मधुरश्च वाद्ये स्नातस्य तस्यासु शुभे च वस्त्रे ददौ मुनिर्भूप विभूषिते द्वे परिधाय वस्त्रं च कृतोत्तरेया कृतक्रियो विष्णुपूजां चकार मुनिश्च दुग्धान्नमयं महागिरिं नृपाय भृत्याय च दत्तवानस यावत् स राजा बुभुजे स भृत्या तावच्च सूर्यो गतवान् नृपस्तं रात्रौ च गीतादिवनौ ययुक्ता शेते स राजा मुनिनिर्मिते गृहे ततः प्रभाते विमले स्वप्नब्धमिवाभवत् भूमिभागं ततः कञ्चित् दृष्ट्वा सोचिन्तयन् नृपः किमियं तपसा शक्तिर्मुनेरस्य महात्मनः सुरभ्या वा महाभागा ब्रूहि मे त्वं पुरोहितः इत्युक्ता कार्तवीर्येण तमुवाच पुरोहितः मुने सामर्थ्यव्युपस्ते सिद्धिश्चेयं हि गो नृप तथापि सा न हर्तव्या त्वया लोपान्नराधिपः यस्त्वेतां हर्तुमिच्छेद् वै तस्य नाशो ध्रुवं भवेत् अथ मन्त्रे परप्राह ब्रह्मणो ब्रह्मणप्रियः राज्यकार्यं न पश्येद् वै स्वपक्षस्यैव पोषणात् हे राजस्त्वे तिष्ठन्ते गृह्णानि विविधानि च तथा सुवर्णपात्राणि शयनादीनि च स्त्रियः तां धेनुं प्राप्य राजेन्द्र लीयमानानि तत्क्षणात् अस्माभिस्तत्र दृष्टानि नेयता धेनुरुत्तमा तवेयं योग्या राजेन्द्र यदिच्छसि महामते गत्वाहमानयिष्यामि आज्ञा मे देहि भूभुजा इत्युक्तो मन्त्रिणा राजा तथेत्याह नृपोत्तमा सचिवस्तत्र गत्वाथ सुरभे हर्तुमारभत वारयामास सचिवं जमदग्ने समतन्ततः राज्ययोग्यामिमान् ब्रह्मन् देहि राज्ञे महामते त्वं तु शाकफलाहारे किं भिन्वा ते प्रयोजनम् इत्युक्त्वा तं बलाद्धृत्वा नेतुं मन्त्रे प्रचक्रमे पुनः सभार्यसा मुने वारयामास तं नृपम् ततो मन्त्रे सुदृष्टात्मा मुनिं हत्वा तु तं नृप ब्रह्महा नेतुमारेभे वायुर्मार्गेण सागता राजा च क्षुब्धहृदयो ययो माहिष्मतिं पुरीं मुनिपत्नीं सुदुःखार्ता रोदयन्ते वृषं तदा त्रिसप्त कृत्वा स्वां कुक्षे ताडयामास पार्थिव तच्छृण्वन्नागतो राम गृहीता परशुस्तदा पुष्पादीनि गृहीत्वा तु वनान्मातरमब्रवीत् अलमम्ब प्रहारेण निमित्ताद्विदितं मया हनिष्यामि दुराचारम् अर्जुनं दुष्टमन्त्रिणं त्वयैकाविंशवारेण यस्मात् कुक्षिश्च ताडिता ते सप्त कृत्वा तस्मात् हनिष्ये भुवि पार्थिवान् इति कृत्वा प्रतिज्ञां स गृहीत्वा परशुं यय
माहिष्मतिं पुरीं प्राप्य कार्तवीर्यं मथावयत् युद्धार्थमागतस्तोऽथ अनेकाक्षौहिणीयुतः तयोर्युद्धमभूत् तत्र भैरवं लोमहर्षणम् पिशितश्चिज्जनानन्दं शस्त्रास्त्रशतसङ्कुलम् तथा परशुरामो भून् महाबलपराक्रमः परं ज्योतिरचिन्त्यात्मा विष्णुकारणमूर्तिमान् कार्तवीर्यबलं सर्वम् अनेके क्षत्रिये सह हत्वा निपात्य भूमातो परमाद्भुतविक्रमः कार्तवीर्यस्य बाहूनां वनं चिच्छेदरोषवान् छिन्ने बाहुवने तस्य शिरश्चिच्छेद भार्गवः विष्णुहस्ताद्वधं प्राप्य चक्रवर्ती स पार्थिवः दिव्यरूपधर श्रीमान् दिव्यगन्धानुलेपनः दिव्यं विमानमारुह्य विष्णुलोकम् अवाप्तवान् क्रोधात् परशुरामोऽपि महाबलपराक्रमः त्रिसप्त कृत्वो भूम्यां वैपार्थिवान् जगानस क्षत्रियाणां वधात्तेन भूमिर्भारोऽवतारितः भूमिश्च सकला दत्ता कश्यपाय महात्मने इत्येषा जामदग्नाख्य प्रादुर्भावो मयोदितः यश्च तच्छृणुयाद्भक्त्या सर्वपापे प्रमुच्यते अवतीर्य भूमौ हरिरेश साक्षात् त्रिसप्त कृत्वा क्षितिपान् निहत्य सः छात्रं च तेजो प्रविभज्य राजन् रामस्थितोऽद्यापि गिरौ महेन्द्रे इति श्रीनरसिंहपुराणे परशुराम प्रादुर्भावो नाम षट्चत्वारिंशत्तमोऽध्यायः। अथ सप्तचत्वारिंशतोऽध्यायः। श्री राम अवतार की कथा, श्री राम के जन्म से लेकर विवाह तक के चरित्र। श्री मार्कंडेय उवाच शृणु राजन् प्रवक्ष्यामि प्रादुर्भावं हरे शुभं निहतो रावणो येन सगणो देवकण्टकः ब्रह्मणो मानसपुत्र पुलस्त्यो भूमहामुनिः तस्य वै विश्रवा नाम पुत्रो भूतस्य राक्षसः तस्माज्जातो महावीरो रावणो लोकरावणः तपसा महता युक्ता सतु लोकानुपद्रवत् सेन्द्रादेवाजितास्तेन गन्धर्वा किन्नरस्तथा यक्षाश्च दानवाश्चैव तेन राजन् विनिर्जिता स्त्रियश्चैव स्वरूपिण्यो हृतास्तेन दुरात्मना देवादीनां नृपश्रेष्ठ रत्नानि विविधानि च रणे कुबेरं निर्जित्य रावणो बलदर्पितः तत्पुरीं जगृहे लङ्कां विमानं चापि पुष्पकम् तस्यां पुर्यां दशग्रीवो राक्षसामधिपोऽभवत् पुत्राश्च बहवस्तस्य बभूवुरमितोजसः राक्षसाश्च तमाश्रित्य महाबलपराक्रमाः अनेन कोटयो राजन् लङ्कायां निवसन्ति ते देवान् पितॄन् मनुष्याश्च विद्याधरगणानपि यक्षाश्चैव ततः सर्वे घातयन्ति दिवानिशम् सन्त्रस्तं तद्भयादेव जगदासीच्चराचरम् दुःखाभिभूतमत्यर्थं सम्बभूव नराधिप एतस्मिन्नेव काले तु देवास्तेन्द्रा महर्षयः सिद्धा विद्याधराश्चैव गन्धर्वा किन्नरास्तथा गुह्यका भुजगा यक्षा ये चान्ये स्वर्गवासिनः ब्रह्माणमग्रतः कृत्वा शङ्करं च नराधिप ते ययोर्हत विक्रान्ता क्षीराब्धिस्तटमुत्तमम् तत्राराध्य हरिं देवा तस्थो प्राञ्जलयस्तदा ब्रह्मा च विष्णुमाराध्य गन्धपुष्पादिभिः शुभे प्राञ्जलि प्रणतो भूत्वा वासुदेवमथस्तुवत् ब्रह्मोवाच नमः क्षीराब्धिवासाय नागपर्यङ्कशायिने नमः श्रीकरसंस्पृष्ट दिव्यपादाय विष्णवे नमस्ते योगनिद्राय योगान्तर्भाविताय च ताक्षासनाय देवाय गोविन्दाय नमो नमः नमः क्षीराब्धिकालोल स्पृष्टमात्राय शाङ्गिणे नमो रविन्दपादाय
पद्मनाभाय विष्णवे भक्तार्चितसुपादाय नमो योगप्रियाय वै शुभांगाय सुनेत्राय माधवाय नमो नमः सुकेशाय सुनेत्राय सुललाटाय चक्रिणे सुवक्त्राय सुकर्णाय श्रीधराय नमो नमः सुवक्षसे सुनाभाय पद्मनाभाय वै नमः शुभ्रवे चारुदेहाय चारुदन्ताय शाङ्गिणे चारुजङ्घाय दिव्याय केशवाय नमो नमः सुनखाय सुशान्ताय सुविद्याय गदाभृते धर्मप्रियाय देवाय वामनाय नमो नमः असुराग्नाय चोग्राय रक्षुघ्नाय नमो नमः देवानामार्तिनाशाय भीमकर्म कृते नमः नमस्ते लोकनाथाय रावणान्तकृते नमः मार्कण्डेय उवाच इति स्तुतो ऋषिकेश तुतोऽसा परमेष्ठिना स्वरूपं दर्शयित्वा तो पितामहमुवाचः किमर्थं तो सुरैः सार्धम् आगतस्त्वं पितामह यत्कार्यं ब्रूहि मे ब्रह्मन् यदर्थं संस्तुतस्त्वया इत्युक्तो देवदेवेन विष्णुना प्रभविष्णुना सर्वदेवगणैः सार्धं ब्रह्मा प्राह जनार्दनम् ब्रह्मोवाच नाशितं तो जगत्सर्वं रावणेन दुरात्मना स्थेन्द्रापराजितास्तेन बहुशो रक्षसा विभो राक्षसैर्भक्षिता मर्त्या यज्ञाश्चापि विदोषिता देवकन्या हृतास्तेन बालाच्छतसहस्रशः त्वामृते पुण्डरीकाक्ष रावणस्य वधं प्रते न समर्था यतो देवा त्वमतस्तद्वधं कुरु इत्युक्तो ब्रह्मणा विष्णुर्ब्रह्माणमिदमब्रवीत् शृणुस्व भवेतो ब्रह्मन् यद्वदामि हितं वचः सूर्यवंशोद्भव श्रीमान् राजासीत् भुवि वीर्यवान् नाम्ना दशरथाख्यात तस्य पुत्रो भवाम्यहम् रावणस्य वधार्थाय चतुर्धांशेन सत्तमा स्वाशर्वानररूपेण सकला देवतागणाः वतार्यन्ता विश्वकर्त्रे स्यादेवं रावणक्षयः इत्युक्तो देवदेवेन ब्रह्मालोकपितामहः देवाश्चाते प्रणम्याथ मेरुपृष्ठं तदा ययुः स्वांसर्वानररूपेण अवतेरुश्च भूतले अथ पुत्रो दशरथ मुनिर्भिर्देवपारगै इष्टिं तु कारयामास पुत्रप्राप्ते करिं नृपः तथा सौवर्णपात्रस्थं हविरादाय पायसं वह्निकुण्डात् समुत्तस्थो नूनं देवेन नोदितः आदाय मुनयो मन्त्रा चक्रुपिण्डद्वयं शुभं दत्ते कौशल्यके द्वे पिण्डे मन्त्रमन्त्रिते ते पिण्डप्राशने काले सुमित्राया महामते पिण्डाभ्यामल्पमल्पं तु सुभागिन्यां प्रयच्छतः ततस्ता प्राशयामास राजपत्न्यो यथाविधिः पिण्डान् देवा कृतान् पाश्य प्रापुर्गर्भान्न निन्दितान् एवं विष्णुर्दशरथ जातस्तत्पत्निषु त्रिषु स्वास्य लोकहितायैव चतुर्धां जगते पते रामश्च लक्ष्मणश्चैव भरतः शत्रुघ्न एव च जातकर्मादिकं प्राप्य संस्कारं मुनिसंस्कृतं मन्त्रपिण्डवशाद्योगं प्राप्य चेरुर्यथार्भकाः रामश्च लक्ष्मणश्चैव सह नित्यं विचेरतो जन्माद्कृतसंस्कारो पितुप्रीतिकरो नृप ववृधाते महावीर्य श्रुते शब्दातिलक्षण भरत कैकयो राजन् भ्रात्रा सह गृहे वसत् वेदशास्त्राणि बुबुधे शस्त्रशास्त्रं नृपोत्तमः एतस्मिन्नेव काले तु विश्वामित्रो महातपाः यागेन यष्टुमारेभे विधिना मधुसूदनं सतविघ्नेन यागोभो द्राक्षसर्बहुशः पुरा भेतुं न यागरक्षार्थं सम्प्राप्तो रामलक्ष्मणो विश्वामित्रो नृपश्रेष्ठ तत्पितुर्मन्दिरं शुभं दशरथस्तु तं दृष्ट्वा प्रत्युत्थाय महामतिः अर्घपाद्यादिविधिना
विश्वामित्रमपूजयत्। स पूजितो मुनिप्राह राजानं राजसन्निधौ। शृणु राजन् दशरथ यदर्थमहमागतः। सत्कार्यं नृपशार्दूल कथयामि तवाग्रतः। राक्षसैर्नशितो यागो बहुशो मे दुरास्तते। यज्ञस्य रक्षणार्थं मे देहि त्वं राम लक्ष्मण। राजा दशरथ श्रुत्वा विश्वामित्रवचो नृप विषण्णवदनो भूत्वा विश्वामित्रम् उवाचः। बालाभ्यां मम पुत्राभ्यां किं ते कार्यं भविष्यति। अहं त्वया सहागत्य शक्त्या रक्षामि ते मखम्। राज्ञस्तु वचनं श्रुत्वा राजानं मुनिरब्रवीत्। रामोऽपि शक्नुते नूनं सर्वान् नाशयितुं नृप। रामेणैव हि ते शक्या न त्वया रक्षसा नृप। अतो मे देहि रामं च न चिन्तां कर्तुमर्हसि। इत्युक्तो मुनिना तेन विश्वामित्रेण धीमता। तूष्णीं स्थित्वा क्षणं राजा मुनिवर्यमुवाचः। यद्ब्रवीमि मुना श्रेष्ठ प्रसन्नस्त्वं निबोध मे। राजीवलोचनं रामम् अहं दास्ते सहानुजम्। किं त्वस्य जननीं ब्रह्मन् अदष्ट्वेनं मरिष्यते। अतोऽहं चतुरङ्गेण बलेन सहितो मुने। आगत्य राक्षसान् हन्मि तेवं मे मनसि स्थितम्। विश्वामित्र पुनः प्राह राजानाममितोज्जसम्। नाज्ञो रामो नृपश्रेष्ठ स सर्वज्ञ समक्षमः। शेषनारायणावेतो तव पुत्रो न संशयः। दुष्टानां निग्रहार्थाय शिष्टानां पालनाय च अवतीर्णो न सन्देहो गृहे तव नराधिप। न मात्र न त्वया राजन् शोकः कार्योऽत्र चण्वपि। निक्षेपे च महाराज अर्पयिष्यामि ते सुतो। इत्युक्तो दशरथस्तेन विश्वामित्रेण धीमता। तच्छापभेतो मनसा नीयतामित्यभाषत। कृच्छात् पिता विनिर्मुक्तं राममादाय सानुजम्। तथा सिद्धाश्रमं राजन् सम्प्रतस्थे स कौशिकः। तं प्रस्थितमथालोक्य राजा दशरथस्तदा अनुव्रज्य ब्रवीदेतत् वचो दशरथस्तदा। अपुत्रोऽहं पुरा ब्रह्मन् बहुभे काम्यकर्मभिः। मुनिप्रसादादधुना पुत्रवानस्मि सत्तम। मनसा तद्वियोगं तु न शक्षामि विशेषतः। त्वमेव जानासि मुने नीत्वा शीघ्रं प्रयच्छ मे। इत्येवमुक्तो राजानं विश्वामित्रो ब्रवीत् पुनः। समाप्त यज्ञश्च पुनरेष्ये रामं च लक्ष्मणं स्मृतम्। सत्यपूर्वं तु दास्यामि न चिन्तां कर्तुमर्हसि। इत्युक्त्वा प्रेषयामास रामं लक्ष्मणसंयुतम्। अनिच्छन्नपि राजा स मुनिशापभयान् नृपः। विश्वामित्रस्तुतो गृह्य अयोध्यायाय ययौ शनैः। सर्यवास्तेरमासाद्य गच्छन्नैव स कौशिकः। तयो प्रीत्या स राजेन्द्र द्वे विद्ये प्रथमं ददौ। बलामतिबलां चैव समन्त्रे च ससङ्ग्रहे। चुत्पिपासापनयने पुनश्चैव महामतिः। अस्त्रग्राममशेषं तु शिक्षयित्वा तुतो दता। आश्रमाणि च दिव्यानि मुनीनां भावितात्मनां। दर्शयित्वा उषित्वा च पुण्यस्थानेषु सत्तमः। गङ्गामुत्तीर्य शोणस्य तीरमासाद्य पश्चिमम्। मुनिर्धार्मिकसिद्धाश्च पश्यन्तो रामलक्ष्मण। ऋषिभ्यश्च वरान् प्राप्य तेन नीतो नृपात्मज। ताटकाया वनं घोरं मृत्योर्मुखमिवापरम्। गते तत्र नृपश्रेष्ठ विश्वामित्रो महातपाः। राममक्लिष्टकर्माणम् इदं वचनमब्रवीत्। राम राम महाबाहो ताटकानाम रक्षसे। रावणस्य नियोगेन वसत्यस्मिन् महावने। तया मनुष्या बहव मुनिपुत्रा मृगास्तथा। निहता भक्षिताश्चैव तस्मात् तां वद सत्तम। इत्येवमुक्तो मुनिना रामस्तं मुनिमब्रवीत्। कथं हि स्त्रीवधं कुर्याम् महमद्यं महामुने। स्त्रीवधे तु महापापम्
प्रवदन्ति मनीषिणः। इति रामवच श्रुत्वा विश्वामित्र उवाच तम्। तस्यातो निधनाद्राम जना सर्वे निराकुलाः भवन्ति सततं तस्मात् तस्या पुण्यप्रदो वदः। इत्येवं वादनी मुनौ विश्वामित्रे निशाचरे। आगतासु महाघोरा ताटका विवृतानना। मुनिना प्रेरितो राम तां दृष्ट्वा विवृताननाम्। उद्यते कबुजयष्टिमायतीं श्रोणिलं विपुरुषान्त्रमेखलाम्। तां विलोक्य वनिता वधे घृणाम् पत्रिणां सह मुमोच राघव। शरं सन्धाय वेगेन तेन तस्या उरस्थलम्। विपाटितं द्विधा राजन् सापपात ममार च। घातयित्वा तु तामेवं तावनीयमुनस्तुतौ। प्रापयामास तं तत्र नानारश्निसेवितं। नानाद्रुमलताकिरणं नानापुष्पोपशोभितं। नानानिर्झरोत्ताढ्यं विन्ध्यशैलान्तरस्थितं। शाकमूलफलोपेतं दिव्यसिद्धाश्रमं स्वकम्। रक्षार्थं तावभोस्थाप्य शिक्षयित्वा विशेषतः। ततश्चारब्धवान् यागं विश्वामित्रो महातपाः। दीक्षां प्रविष्टे च मुनौ विश्वामित्रे महात्मने। यज्ञे तु वितते तत्र कर्म कुर्वन्ति ऋत्विजः। मारीचश्च सुबाहुश्च बवश्चान्यराक्षसाः आगता यागनाशाय रावणेन नियोजिताः। तानागतान् सविज्ञाय रामः कमललोचनः शरेणापातयामास सुबाहुं धरणीतले। असेक् प्रवाहं वर्षन्तं मारीचं भल्लुकेन तु। प्रताड्यानेतवान्नब्धिं यथा पर्णं तु वायुना। शेषांस्तु हतवान् राम लक्ष्मणश्च निशाचरान्। रामेण रक्षितमखो विश्वामित्रो महायशाः। समाप्य यागं विधिवत् पूजयामास ऋत्विजान्। सदस्यानपि सम्पूज्य यथार्हं च हरिद्दिरम्। रामं च लक्ष्मणं चैव पूजयामास भक्तितः। ततो देवगणस्तुष्टो यज्ञभागेन सत्तमा। ववर्षा पुष्पवर्षं तु रामदेवस्य मूर्धने। निवार्य राक्षसभयं कारयित्वा तु तन्मखम्। श्रुत्वा नानाकथा पुण्या रामो भ्रात्रे समन्वितः। तेन नेतो विनितात्मा अहल्या यत्र तिष्ठते। व्यभिचारान् महेन्द्रेण भर्त्रा शप्ता हि सा पुरा। पाषाणभूता राजेन्द्र तस्य रामस्य दर्शनात्। अहल्या मुक्तशापा च जगाम गौतमं प्रति। विश्वामित्रस्ततस्तत्र चिन्तयामास वेक्षणम्। कृतदारो मया नेयो रामः कमललोचनः। इति सञ्चित्यतो गृह्य विश्वामित्रो महातपाः। शिष्ये परिवृत्तो ने कैर्जगाम मिथिलं प्रति। नानादेशादथायाता जनकस्य निवेशनम्। राजपुत्रा महावीर्या पूर्वं सीताभिकाङ्क्षिणः। तान् दृष्ट्वा पूजयित्वा तु जनकश्च यथार्हतः। यत्सीताया समुत्पन्नं धनुर्महेश्वरं महत्। अर्चितं गन्धमालाभे रम्यशोभा समन्विते। रङ्गे महति विस्तीर्णे स्थापयामास तद्धनुः। उवाच च नृपान् सर्वान् तदोच्चैर्जनको नृपः। आकर्षणादिदं येन धनुर्भग्नं नृपात्मजाः। तस्येयं धर्मतो भार्या सीता सर्वाङ्गशोभना। इत्येवं श्राविते तेन जनकेन महात्मना। क्रमादादायते तत्तो सज्जीकर्तुं मथा भवन्। धनुषा ताडिता सर्वे क्रमात्तेन महीपते। विधोया पतिता राजन् विरजास्तत्र पार्थिवा। तेषु भग्नेषु जनकस्तद्यनुस्त्रम्बकं नृपः। संस्थाप्य स्थितवान् वीर रामागमनकाङ्क्षया। विश्वामित्रस्ततः प्राप्तो मिथिलाधिपते गृहम्। जनकोऽपि च तं दृष्ट्वा विश्वामित्रं गृहागतं। रामलक्ष्मणसंयुक्तं शिस्तिश्चाभिगतं तदा। तं पूजयित्वा विधिवत् प्राज्ञं विप्रानुयायिनं। रामं रघुपतिं चापि
लावण्यादिगुणैर्युतं शीलाचारगुणोपेतं लक्ष्मणं च महामतिं पूजयित्वा यथा न्यायं जनकप्रीतिमानसः हेमपीठे सुखासेनं शिष्ये पूर्वापरर्वृतं विश्वामित्रमुवाचाथ किं कर्तव्यं मयेति सः मार्कण्डेय उवाच इति श्रुत्वा वचस्तस्य मुनिप्राह महीपतिम् एष रामो महाराज विष्णु साक्षान् महीपतिः रक्षार्थं विष्टपानां जातो दशरथात्मजः अस्मै सीतां प्रयच्छत्वं देवकन्यामिव स्थिताम् अस्या विवाहे राजेन्द्र धनुर्भङ्गमुदीरितम् तदानय भवधनुर्रर्चयस्व जनाधिप तथेत्युक्त्वा च राजा हि भवचापं तदुभतम् अनेन भूभुजाम्भङ्गे स्थापयामास पूर्ववत् ततो दशरथसुतो विश्वामित्रेण चोदितः तेषां मध्यात् समुत्थाय रामः कमललोचनः प्रणम्य विप्रान् देवान् धनुरादाय तत्तता सज्जं कृत्वा महाबाहो जाघोषं मकरोत्तदा आकृष्यमाणं तु बला तेन भग्नं महद्धनुः सीता च मालमादाय शुभं रामस्य मूर्धनि क्षिप्ता संवरयामास सर्वक्षत्रियसन्निधौ ततस्ते क्षत्रिया क्रुद्धा राममासाद्य सर्वतः मुमुचो शरजालानि गर्जयन्तो महाबलाः तान्निरीक्ष्य ततो राम धनुरादाय वेगवान् जाघोषतलघोषेण कम्पयामास तान् नृपान् चिच्छेदा शरजालानि तेषां स्वास्त्रे रथंस्ततः धनुषीं च पताकाश्च रामचिच्छेदलीलया संनय्य स्वबलं सर्वं मिथिलाधिपतिस्ततः जामातरं रणे रक्षन् पाष्णिग्राहो बभूवः लक्ष्मणश्च महावीरो विद्राव्य युधितान् नृपान् हस्ते स्वाञ्जगृहे तेषां स्यन्दनानि बहूनि च वाहनानि परित्यज्य पलायन् परान् नृपान् तानि हन्तुं च धावत्स पृष्ठतो लक्ष्मणस्तदा मिथिलाधिपतिस्ततं वारयामास कौशिकः जितसेनं महावीरं रामं भ्रात्रा समन्वितम् आदाय प्रविवेशाथ जनक स्वगृहं शुभं दूतं च प्रेषयामास तदा दशरथाय सः श्रुत्वा दूतमुखात् सर्वं विदितार्थं सपार्थिवः सभार्या ससुत श्रीमान् हस्त्यश्वररथवाहनः मिथिलामाजगमामासो स्वबलेन समन्वितः जनकोऽप्यस्य सत्कारं कृत्वा स्वां च सुतां ततः विधिवत् कृच्छुल्कां तां ददौ रामाय पार्थिवः अपरश्च सुतस्तिस्रौ रूपवत्या स्वलङ्कृताः त्रिभ्यस्तु लक्ष्मणादिभ्यः स्वकान्यौ विधिवत् ददौ एवं कृतविवाहोऽसौ रामः कमललोचनः भ्रातृभिर्मातृभिः सार्धं पित्रा बलवता सह दिनानि कतिचित् तत्र स्थितो विद्वद्भोजने ततो योध्यापुरीं गन्तुम् उत्सुकं सस्तुतं नृपं दृष्ट्वा दशरथं राजा सीताय प्रददौ वसो रत्नानि दिव्यानि बहूनि दत्त्वा रामाय वस्त्राण्यतिशोभनानि हस्तस्वदासान्नपि कर्मयोग्यान् दासी जनाश्च प्रवरास्त्रियश्च सीतां सुशीलां बहुरत्नभूषितां रथं समारोप्य सुतां स्वरूपां वेदादिघोषैर्बहुमङ्गलैश्च सम्प्रेषयामास सपार्थिवो बले प्रेषयित्वा सुतां दिव्यां नत्वा दशरथं नृपं विश्वामित्रं नमस्कृत्य जनकः सन्निवृत्तवान् तस्य पत्न्यो महाभाग शिक्षयित्वा सुतां तदा भर्ते भक्तिं कुरु शुभे श्वश्रूणां ससुरस्य च श्वश्रूणामर्पयित्वा तां निवृत्ता विविशो परं ततस्तु रामं गच्छन्तं मयोध्यां प्रबलान्वितं श्रुत्वा परशुरामो वै
पन्थानं सन्दृरोदः तं दृष्ट्वा राजपुरुषा सर्वे ते दीनमानसाः आसीत् दशरथश्चापि दुःखशोकपरिप्लुतः सभार्या सपरिवारो भार्गवस्य भयान् नृप ततो ब्रवीज्जनान् सर्वान् राजानं चास्तु दुःखितं वसिष्ठश्चोर्जयित्तपा ब्रह्मचारी महामुनिः वसिष्ठ उवाच युष्माभिरत्र रामार्थं न कार्यं दुःखमण्वपि पित्रा वा मातृभिर्वापि अन्यभृत्ये जनैरपि अयं हि नृपते राम साक्षाद् विष्णुस्ततो गृहे जगतः पालनार्थाय जन्म प्राप्तो न संशयः यस्य संकृत्य नामापि भवभीति प्रणश्यते ब्रह्ममूर्तं स्वयं यत्र भयादेतस्तत्र का कथा यत्र संकीर्त्यते राम कथामान्नमवै प्रभो नोपसर्ग भयं तत्र नाकालमरणं नृणाम् इत्युक्ते भार्गवो रामो महाग्रतस्थितं त्यज त्वं राम संज्ञां तु मया वासगरं कुरु इत्युक्ते राघव प्राह भार्गवं तं प्रतिस्थितं रामसंज्ञां कुतस्त्यक्षे त्वया योऽस्य स्थिरो भव इत्युक्त्वा तं पृथक् स्थित्वा रामो राजीवलोचनः जाघोषकरोद्वीरो वीरस्यैवाग्रतस्तदा ततः परशुरामस्य देहान्निष्क्रम्य वैष्णवं पश्यतां सर्वभूतानां तेजो राममुखे विशत् दृष्ट्वा तं भार्गवो राम प्रसन्नवदनो ब्रवीत् राम राम महाबाहो रामस्त्वं नात्र संशयः विष्णुरेव भवान् जातो ज्ञातोऽस्यामद्य मया विभो गच्छ वीरा यथा कामं देवकार्यं च वै कुरु दुष्टानां निधनं कृत्वा शिष्टांश्च परिपालय याहि त्वं स्वेच्छया राम अहं गच्छे तपोवनम् इत्युक्त्वा पूजितस्तैस्तु मुनिभावेन भार्गवः महेन्द्रादिं जगामाथ तपसे धृतमानसः ततस्तो जातहर्षास्ते जना दशरथश्च पुरीमयोध्यां सम्प्राप्य रामेण सह पार्थिवः दिव्यशोभां पुरीं कृत्वा सर्वतो भद्रशालिनीं प्रत्युत्थाय ततः पौरा शङ्कतुर्यादिविस्वने विशन्तं राममागत्य कृतदारं रणे जितं तं वीक्ष्य हर्षिता सन्तो विविशुस्ते न वै पुरीं तो दृष्ट्वा स मुनिः प्राप्तो रामं लक्ष्मणमन्तिके दशरथाय तत्पित्रे मातृभिश्च विशेषतः तौ समर्प्य मुनिः श्रेष्ठ तेन राज्ञा च पूजितः विश्वामित्रश्च सहसा प्रतिगन्तुं मनोदधे समर्प्य रामं स मुनिं सहानुजं सभार्यमग्रे पितुरेकवल्लभं पुनः पुनः श्राव्य हसन् महामती जगाम सिद्धाश्रममेवमात्मनः इति श्रीनृसिंहपुराणे रामप्रादुर्भावे 47 अथ 48 श्रीराम वनवास राजा दशरथ का निधन तथा वन में राम भरत की भेंट। मार्कंडेय उवाच तदारो महातेजा राम कमललोचनः पित्रे सुमहतिं प्रीतिं जनानामुपपादयन् अयोध्यायां स्थितो राम सर्वभोग समन्वितः प्रीत्यानन्दत्ययोध्यायां रामे रघुपतो नृप भ्रात्रा शत्रुघ्न सहितो भरतो मातुलं ययो ततो दशरथो राजा प्रसमीक्ष्य सुशोभनं युवानं बलिनं योग्यं भूपसिद्धे सुतं कविम् अभिषेच्य राज्यभारं रामे संस्थाप्य वैष्णवं पदं प्राप्तुं महद्यत्नं करिष्यामीत्यचिन्तयन् सञ्चित्य तत्परो राजा सर्वदिक्षु समादिशत् प्राज्ञान् भृत्यान् महीपालान् मन्त्रिणश्च त्वरान्वितः रामाभिषेकद्रव्याणि ऋषिप्रोक्तानि यानि वे तानि भृत्या समाहृत्य शीघ्रमागन्तुमर्हथ दूतमागत्य समादेशा सर्वदिक्षु नराधिपान् आहूयातान् समाहृत्य शीघ्रमागन्तुमर्हथ अयोध्यापुरमत्यर्थं सर्वशोभा समन्वितं जना कुरुत सर्वत्र नृत्यगीतादिनन्दितं पुरवासे जनानन्तं देशवासि मनप्रियं रामाभिषेकं विपुलं सो भविष्यति जनाथ च सुत्वेथं मन्त्रिणा प्राहुस्तं नृपं प्रणिपत्य च शोभनं मे मतं राजं यदिदं परिभाषितं रामाभिषेकमस्माकं सर्वेषां च प्रियङ्करम् इत्युक्तो दशरथस्थान्यान् सर्वान् पुनरब्रवीत् आनेयन्तां द्रुतं सर्वे सम्भारा मम शासनात्
सर्वतः सारभूता च पुरे चेयं समन्ततः अद्य शोभान्विता कार्या कर्तव्यं याज्ञमण्डलम् इत्येव मुक्ता राज्ञा ते मन्त्रिणो शीघ्रकारिणः तथैव चक्रुक्तस्ते सर्वे पुनः पुनरुदिता प्राहर्ष स प्राजा च शुभं दीनमुदिच्ययन् कौशल्या लक्ष्मणश्चैव सुमित्रा नगरोज्जनः रामाभिषेकमाकर्ण्यं मुदा प्राप्याति हर्षितः श्वश्रुयो सम्यक् शुश्रूषणपरास्तु सा मुदान्विता स्थिता सेता भर्तुराकर्ण्यशोभनम् शोभान्विभ्य श्रेतु रामस्य विदितात्मनः दासेतु मन्थरा नाम्ने कैकेय्या कुब्जरूपिणी स्वां स्वामिनीं तु कैकेयीमिदं वचनमब्रवीत् शृणु आज्ञे महाभाग्ये वचनं मम शोभनम् त्वत्पितस्तु महाराजस्तव नाशय चोद्यतः रामोऽसौ कौसलीपुत्रश्वो भविष्यति भूपतिः वसुवाहनकोशादि राज्यं स सकलं शुभे भविष्यत्पद्य रामस्य भरतस्य न किञ्चन भरतोऽपि गतो दूरं मातुलस्य गृहं प्रति।